च तस्माज्ञात् सर्वभूतानां सर्वतस्मृतवाच्यतिष्ठदशाङ्गोलम् पुरुष एवेदग्गं सर्वं यद्भूतं यच्च भाव्यम् उतामृतवशेषानो यदन्येनातिरोहति हेतावानस्य महिमा दोषायां च पुरुषपादोष विश्वभूतानि त्रिपादशामृतं दिवे त्रिपादोर्ध्व उदयत्पुरुषः पादोषे भवत्पुनः ततो विक्वं व्यक्रामत्साशनानशने अभेदतो विराड जायत विराजो अधिपूरुषः सजातो पश्चात् भूमिमतो पुरा तस्माद्यज्ञात् सर्वभूतः संवृतं मृगराजम् पशून्ताञ्चक्रे वायुव्यानारण्य रम्याश्च ये तस्माद्यज्ञात् सामानि जगनिरे छन्द घोषि जगनिरे तस्मादजायत तस्मादस्वा अजायन्त ये केशोभया आवोह जगनिरे तस्माज्जाता अजावयः तञ्जग्न्यम्बरे प्रोक्षन्न पुरुकञ्जातमकृतः येन देवा अयजन्त साध्यारिघयचले यत्पुरुकं यद तो मोबाइल ए पूछड़ कोई रो मिठा मिठा